श्रीमद् वाल्मीकि रामायणं अयोध्याकाण्डं एकादशः सर्गः। कैकेय्या स्वाभीष्टदाने प्रचोदितो दशरथस्तत्प्रतिज्ञे कैकेय्यपि च तत्र देवान् साक्षीकृत्य देवासुरसङ्ग्रामवृत्तं संस्मार्य तत्र प्रतिज्ञातौ वरौ रामनिर्वासनभरताभिषेचनरूपेण वव्रे। तं मन्मथशरैर्विद्धं कामवेगवशानुगम् उवाच पृथिवीपालं कैकेयी दारुणं वचः। नास्मि विप्रकृता देव केनचिन्नावमानिता, अभिप्रायस्तु मे कश्चितमिच्छामि त्वया कृतम्। प्रतिज्ञां प्रतिजानीष्व यदि त्वं कर्तुमिच्छसि अत ते व्याहरिष्यामि यथाभिप्रार्थितं मया। तामुवाच महाराज कैकेयीमीषद् उत्स्मयः, कामी हस्तेन संगृह्य मूर्धजेषु भुवि स्थिताम्। अवलिप्तेन जानासि त्वत्तः प्रियतरो मम मनुजो मनुजव्याघ्रात् आमादन्यो च न विद्यते तेनाजयेन मुख्येन राघवेन महात्मना। शपेते जीवनार्हेण ब्रूहि यन्मनसे सेप्सितम्। यं मुहूर्तमपश्यस्तु न जीवेतमहं ध्रुवं तेन रामेण कैकेयी शपेते वचनक्रियाम्। आत्मना चात्मजैश्चान्यैर्वृणे यं मनुजशभं तेन रामेण कैकेयी शपेते वचनक्रियाम्। भद्रे हृदयमप्येतत् अनुमृष्योद्धरस्वत्मे एतत्समीक्ष्य कैकेयी ब्रूहि यत्साधु मन्यसे। बलमात्मनि पश्यन्ति न विशङ्कितुमर्हसि करिष्यामि तव प्रीतिं सुहृतेनापि ते शपे। सा तदर्थमना देवी तमभिप्रायमागतं निर्माध्यस्थाच्यहर्षाश्च बभाषे दुर्वचं वचः। तेन वाक्येन संहृष्टा तमभिप्रायमात्मनः व्याजहार महाघोरम् अभ्यागतमिवान्तकम्। यथा क्रमेण शपसे वरं मम ददासि च तच्छृण्वन्तु त्रयं स्त्रिशद् देवासेन्द्रपुरोगमाः चन्द्रादित्यौ नभश्चैव ग्रह रात्यः नीदिशः। जगच्च पृथिवी चेयं सगन्धाः स राक्षसाः निशाचराणि भूतानि गृहेषु गृहदेवताः। यानि चान्यानि भूतानि जानीयुर्भाषितं तव सत्यसन्धो महातेजा धर्मज्ञः सत्यवाक्शुचिः। वरं मम ददात्येष सर्वे शृण्वन्तु दैवताः। इति देवी महेश्वासं परिगृह्याभिशस्य च ततः परमुवाचेदं वरदं काममोहितम्। स्मर राजन् पुरा वृत्तं तस्मिन् देवासुरे रणे तत्र त्वां व्यावयत् यच्छ दृस्व तव जीवितमन्तरा। तत्र चापि मया देव यत्त्वं समभिरक्षितः जाग्रत्या यतमानायास्ततो मे प्रददौ वरौ। तौ दत्तौ च वरौ देव निक्षेपौ मृगयाम्यहं तवैव पृथिवीपाल सकाशे रघुनन्दन। तत्प्रतिश्रुत्य धर्मेण न चेद्धास्यसि मे वरम्। अद्यैव हि प्रहास्यामि जीवितं त्वद्विमानिता। वाङ्मात्रेण तदा राजा कैकेय्या स्ववशं कृतः प्रचस्कन्दविनाशाय पाशं मृगम् इवात्मनः। ततः परमुवाचेदं वरदं काममोहितं। वरौ
देयौ त्वया देव तदा दत्तौ महीपते तौ तावत् अहमद्यैव वक्ष्यामि शृणु मे वचः अभिषेकसमारम्भो राघवस्योपकल्पितः अनेनैवाभिषेकेन भरतो मेऽभिषिच्यताम् यो द्वितीयो वरो देव दत्तः प्रीतेन मे त्वया तदा देवासुरे युद्धे तस्य कालोऽयमागतः नवपञ्चचवर्षाणि दण्डकारण्यमाश्रितः चिराजिनधरो धीरो रामो भवतु तापसः भरतो भजतामद्य यौवराज्यमकण्टकम् एष मे परमः कामो दत्तमेव वरं वृणे अद्य चैव हि पश्येयं प्रयान्तं राघवं वने सराजराजो भव सराजराजो भव सत्यसङ्गरः कुलञ्च शीलञ्च हि जन्म रक्ष च परत्र वासे हि वदन्त्यदुत्तमं तपोधनाः सत्यवचो हितं नृणाम् इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्ड एकादशः सर्गः।